नमो नमः। मम नाम देवाशिष पट्नायकः। अहं शिक्षाशास्त्रविभागस्य द्वितीयवर्षे अस्मि। मम कक्षानुक्रमाङ्कः भवति 3अधिक100। अद्य मम विषयः अस्ति योगशारीरिकशिक्षा मध्ये योगस्य स्वरूपं। योगस्य स्वरूपम् आदौ कथयति। भवान् यदा योगविषये किञ्चित् ज्ञानम् अर्जितुम् इच्छति सर्वप्रथमं ज्ञानं भवति योगस्य अर्थः किं भवति। ऐतिहासिकरूपेण इदं कथनं कठिनं वर्तते यत् सम्प्राप्तं भारते योगविद्यायाः आविर्भावः जातः। योगविद्यायाः आविर्भावविषये अनेकेषु ग्रन्थेषु तथा यथा कालं प्रतिपादितं समुपलभ्यते। अतः आवाहमानकालात् इयं विद्या प्रचलेन प्रकाशनेन च आसीत् इति। इयं विद्या विश्वे सर्वान् प्राणिनः अनुप्राणितः। अनया विद्यया एव अनेके स्वीयं सर्वविधं लक्ष्यं मार्गदर्शनं च प्राप्नुवन्ति। योगस्य सामान्य अर्थः। सामान्यरूपेण योगस्य अर्थः मेलनं, योजनं, समाधिः, संयमः भवति। संस्कृतव्याकरणानुसारे योगशब्दः अनेके धातुभिः उत्पन्नः भवति। यथा उदाहरणं भवति युजुर्योगे, युत्समाधौ, युत्संयमेन। पुनः आयाति योगस्य परिभाषा। योगस्य परिभाषा यदि वयं ज्ञातुम् इच्छति तथा नानाग्रन्थेषु योगस्य वर्णनं प्राप्यते। अनेकेन आचार्याः यथाकालं परिस्थितिः अनुकूलं योगः वर्तन्ते प्रतिपादयन्ति च। यथा पतञ्जलेः अनुसारं योगः चित्तवृत्तिनिरोधः। वेदान्तसारानुसारं जीवात्मनः परमात्मनः च मेलनं योगः भवति। गीतामतानुसारं योगः कर्मसु कौशलम् अथवा समत्वं योगः। पुनः आयाति स्वामी विवेकानन्दस्य मतानुसारं योगः कश्चन अनुशिष्टः अभ्यासः वर्तते येन आत्मसाक्षात्कारः भवति। अस्मिन् कार्ये बहूनां वर्णानाम् अभ्यासः अधिकारानुसारं यथा योग अभ्यासः च लक्ष्यसिद्धये भवितुम् अर्हति। पुनः आयाति अतः आयाति योगस्य महत्त्वं किम्। योगस्य महत्त्वम् ऐश्वर्यः, स्वरूपज्ञान, वास्तविकसत्यज्ञानं च महत्त्वपूर्णं भवति इति प्रतिपादयन्ति। पुनः स्वीय यथार्थस्वरूपं परिज्ञाय कुत्रापि सामाजिकपरिप्रेक्ष्यया प्रेरितः न भवति। सर्वेपि स्वस्थिते परिज्ञानेन योगस्य परम उपयोगः सर्वज्ञानाय उपयोगं कर्तुं प्रभवन्ति। जीवने योगदानं नितरां प्रेरणामुखेन सर्वैः करणीयमिति। आश्रमचतुष्टयविषये चिन्तनाय अवसरं लभ्यते। एकत्व बहुत्वस्य यथार्थसम्बन्धः परिज्ञायते। पुनः योगः पुरुषार्थचतुष्टयोः प्राप्ते महत्त्वपूर्णभूमिकाम् अपि निर्वहन्ति। अतः आयाति पुनः पतञ्जलियोगः। अत्र पतञ्जलियोगे वर्तते अष्टाङ्गयोगः एवं तस्य महत्त्वः। 8 योग अङ्गानि। योग अङ्गानि योगसाफल्याय कार्यस्य मनसः इन्द्रियाणां च सिद्धिं कारयति। तदर्थम् 8 योग अङ्गानि आयामरूपेण योगसूत्रे प्रतिपाद्यते। एतद् योग अङ्गानां व्यवह्रियन्ते। तेन च तानि भवन्ति यमः नियम आसन प्राणायाम प्रत्याहार ध्यान धारणा समाधि।
पुनः आयाति यमः अहिंसा सत्यास्तेयः ब्रह्मचर्य परिग्रह यमः अहिंसा आदि पंचकम यमः नाम्ना व्यवह्रियन्ते। आस्तेय अहिंसा अद्रोह वर्तते। ब्रह्मचर्य जितेन्द्रिय इंद्रिय वशीकरणं च यथा महाव्रतादीनां परिपालनं नियमः वर्तते। शौच सल्लोष तपः स्वाधेयश्च प्राणाधीनः। तत्र शौच बाह्यांतर शुद्धिः संतोषः यया प्राप्तये सा संतुष्टः। तपः सुख दुख शोक हर्षादि शोकदर्शादि बिंदूनां सहनम। पुनः आयाति आसनं स्थिरं सुखम आसनं भवति। स्थिरता दीर्घकालं यावत् सुखेन निष्पादनम् आसनम् इति कथयति। अथा पद्मासन सिंध्यासन शीर्षासन योगासनम इत्यादि। पुनः आयाति प्राणायामः तस्मिन् सति श्वासे प्रश्वासयोः गतिविच्छेदः प्राणायामः इति उच्यते। प्राणायामः श्वास प्रश्वासस्य त्रयोः गतिविधेः वर्तते। स च चतुर्विधः ते भवन्ति पूरकः इति गृहीत श्वासस्य अन्तर्निरोधः, रेचकः अंतर्गत प्रश्वासस्य बहिर्निरोधः, बाह्यकुंभकः बाह्यनिरोधस्य वायोः बहिरेव यावत् शक्यः निरोधः, आभ्यन्तरकुंभकः अन्तर्निरोधस्य वायोः अन्तरेव यावत् शक्यः निरोधः। भस्त्रिका यथा धातुमूलः संशोध्यते तथा शरीरमलं प्राणायामेन शोधयति। प्रत्याहार स्वविषय संयोगे चित्तस्य स्वानुकारः इंद्रियाणां प्रत्याहारः वर्तते। इंद्रियाणां स्वविशेष योग्य निवृत्तिः अंतर्मुखी वृत्तिश्च प्रत्याहारः इति अभिधीयते। पुनः आयाति धारणा द्वेष बुद्धि चित्तस्य धारणा। हृदय कमले नासिकाग्रे भ्रूमध्ये अन्यत्र वा कस्मिंश्चित् निर्दिष्ट स्थाने चित्तस्य एकाग्रता धारणा इति व्यवह्रियन्ते। ध्यानं तत्र प्रत्येक्यानता ध्यानम् एकाग्रचित्ते ध्येयस्य वस्तुनः एकाकारः रूपेण प्रवाहः ध्यानम् इति उच्यते। पुनः आयाति समाधिः तदेवार्थ मात्रा निर्भाषं स्वरूपं शून्यः इव समाधिः। सम्यक् अधीयते एकाग्रे क्रियते विक्षेपेन परित्यजते मनः। अत्र स्वसमाधिः धारणा ध्यान समाधयोः त्रयम् एतत् संयमः इति उच्यते। एवं अष्टांगानां साधनेन साधकः स्वचित्तवृत्ति निरोधात् एकांतिक अत्यंतिकं च सुखं विन्द्यते। पुनः वर्तते आसनानां प्रकारः। आसनानां प्रकारः घेरणसंहितायां 32 आसनानि वर्तन्ते। ते वर्तन्ते सिद्ध्यासन, पादासन, भद्रासन, स्वस्तिकासन, सिंहासन, गोमुखासन, वीरासन, धनुरासन, वज्रासन, मुक्तासन, मत्स्यासन, वृक्षासन, मंडूकासन, गरुडासन, सलभासन, उष्ट्रासन, भुजंगासन, शवासन, सुप्तासन, वृषासन, गोरक्षासन, उत्थानासन, उत्थान मंडूकासन, उत्थान कूर्मासन, कुक्कुटासन, संकटासन, उत्कटासन, पश्चिमुत्तानासन, मत्स्यासन, मत्स्येन्द्रासन, मयूरासन, कूर्मासन इत्यादि। एवं आसनानि पुनः द्विविध वर्तते। गतिशील यत्र शरीरस्य गतिः भवति एवं अन्यः भवति
स्थिर आसनः यत्र शारीरिकगतिः न भवति। अपरपक्षे आसनः त्रिविधः भवति। पादासन मुस्वस्थितकासनः, सुखासनं, वज्रासनं ते भवति घनात्मकासनः। पुनः भवति व्ययात्मकासनः, शरीरस्य व्यायामः सम्बन्धः आसनः यद् वर्तते व्यायामकासनः। पुनः भवति विश्रमासन यथा शवासनः, श्वानासनः, शशंकासनः, मकरासनः, बालासनः इत्यादि। अस्तु, नमो नमः, विरमामि।